ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिर्हर्दिवं तोष्टुयमानोऽप्यवणो विभुर्विजयते तराम्। नमस्सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्तस्वरप्रकरणं पठन्तः स्मः। प्रकरणस्य अस्माकं क्रमे तत्र प्रथमः पाठः गतपाठः प्रवृत्तः। अत्र सर्वादौ अस्माभिः सूत्रं पठितं तिङो गोत्रादीनि कुत्सनाभीक्ष्ण्ययोः इति। अस्य सूत्रस्य अर्थः दृष्टः। तिङन्तात् पदात् गोत्रादीनि अनुदात्तानि एतयोः नाम कुत्सनाभीक्ष्ण्ययोः अर्थयोः इति सूत्रस्य अर्थः दृष्टः। सर्वानुदात्तता अत्र भवति, स च निघातः इति नाम्ना व्यवह्रियते व्याकरणसम्प्रदाये व्याकरणनये। पचति गोत्रम् इति कुत्सार्थे उदाहरणं दृष्टं। पचति गोत्रम् इति आभीक्ष्ण्य उदाहरणं दृष्टं। ततः उक्तम् एवं प्रवचनप्रहसनप्रकथनप्रत्यायनादयः इत्युक्तम्। ततः कुत्सनाभीक्ष्ण्यग्रहणं पाठविशेषणम् इत्युक्तम्। तेन अन्यत्रापि गोत्रादिग्रहणे कुत्सनादावेव कार्यं ज्ञेयम् इति। ततः गोत्रादीनि किं, पचति पापं, कुत्सेति किं, खनति गोत्रं, समेत्य कूपम्, अत्र प्रत्युदाहरणविचारः अपि अस्माभिः कृतः। ततः तत्र अग्रिमं सूत्रं पठितं तिङतिङः। अतिङन्तात् पदात् परं तिङन्तं निहन्यते, नाम सर्वानुदात्तीक्रियते, नाम सर्वानुदात्तता तत्र भवति इति भावः। अग्निमीळे इति सूत्रं पठितं। तदनन्तरं निषेधः अपि पठितुमारब्धः। नाम इतः अग्रे निषेधः, इतः आरभ्य निषेधसूत्राणि इति उक्तं तत्र व्याख्यायामपि। तत्र न लुट् इति पठितं सूत्रं। लुडन्तन्न निहन्यते इति सूत्रस्य अस्य अर्थः दृष्टः। श्वः कर्तारौ इति उदाहरणद्वयं दृष्टं। प्रकृते तिङतिङः इत्यस्य प्राप्तिः या भवति सा बाध्यते। ततः निपातैर्यद्यदि हन्त कुविन्ये चेच्चण् कच्चिद्यत्र युक्तम् इति अग्रिमं सूत्रम् अस्माभिः पठितम्। एतत् सूत्रस्य उदाहरणविचारः प्रत्युदाहरणविचारश्च विहितः, परन्तु व्याख्यागतः विचारः अस्य इतोपि अवशिष्टः। अस्य अर्थः दृष्टः एतैः निपातैः युक्तं तिङन्तं न निहन्यते इति। तिङन्तमिति अर्थः अस्माभिः तत्र स्वयं ज्ञेयः भवति। तत्र लाघवेन सूत्रार्थः उक्तः अस्ति। तत्र यदग्नेयस्यामहं त्वम् इति, युवा यदीकृतः इति, कुविदङ्गः आसन् इति, अचित्तिभिश्चकृमा कच्चित् इति, पुत्रासो यत्र पितरो भवन्ति इति च उदाहरणं तत्र दृष्टम्। अपि च तत्र अन्यान् निपातान् आदाय यानि उदाहरणानि अत्र नाम कौमुद्यां नोक्तानि तानि अपि अस्माभिः काशिकाग्रन्थात् दृष्ट्वा अवगतानि। इत्थम् उदाहरणान्तराणि भवन्ति। तत्रापि सूत्रस्य अस्य प्रवृत्तिः, निषेधरूपिणी प्रवृत्तिः अस्माभिः दृष्टा। तत्र गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्।
एतैर्निपातैरिति यद् यदि हन्त कुवित् नेत चेण चण कच्चित् यत्र एतैरित्यर्थः। यद्यदार्थे च हेतौ च विचारे यदि चेच्चणः हन्तहर्षेऽनुकम्पायां वाक्यारम्भविषादयोः। कच्चित् प्रश्ने नेत् निषेधे प्रशंसायां कुवित् स्मृतं यत्रेत्याधारे तत्र मूले कुविदुदाहृतः अन्येप्यूह्याः तत्र ग्रहणं साक्षात् सम्बन्धप्रतिपादनार्थम्। यदग्नेस्यामिति अस्तेर्नियम् चक्रमा कच्चिदिति चक्रमेति लिट् प्रत्ययस्वरेण अन्तोदात्तं कच्चिदयं निपातसमुदायः पदकाले कत् चिदिति विच्छिद्यपाठात् इति तत्र एतावत्पर्यन्तः व्याख्याभागः अस्माभिः गते पाठे पठितः। अयम् अस्माकं क्रमे तिङन्तस्वरप्रकरणस्य प्रथमः पाठः प्रवृत्तः अभूत्। अधुना तावत् तिङन्तस्वरप्रकरणस्य अस्य अस्माकं क्रमे तत्र द्वितीयः पाठः आरब्धः भवति। तत्र निपातैर्यद्यदि हन्त्येत्यादिसूत्रे निपातैः इति कुतः उक्तम्? निपातैः इति दलमादाय तत्र विचारः क्रियते अधुना अग्रे ग्रन्थकारेण। कथयति निपातैः किं यत् कूजति शकटं। सम्यक्। अत्र यत् यः शब्दः वर्तते सः शब्दः अथवा यत् पदं दृश्यमानं वर्तते तत्पदं शत्रन्तं वर्तते, शत्रुप्रत्ययान्तं वर्तते इत्यर्थः। कथयति एतीति यत् यत् इत्येतस्य रूपसिद्धिं कथयति। एति इति यत् कुतः रूपसिद्धिं दर्शयति। इणः शतरिरूपम्, इणो यण् इति यण्, एवं खलु। अतः अत्र यत् इति यद्दृश्यते सः निपातभूतः नास्ति, परन्तु इणधातोः शत्रन्तः प्रयोगः नपुंसकलिङ्गे प्रथमाविभक्तेः एकवचने भवति इति अत्र अवगन्तव्यम् इति अत्रापि तत्र तिङन्तिङः इत्येतस्य निषेधः यथा न स्यात् तदर्थं निपातैः इति ग्रहणं कृतं वर्तते इति भावः। अतः यत् इति निपातः एव भवति इति नास्ति, प्रातिपदिकमपि शत्रन्तं प्रकारान्तरेण सिद्ध्यति इति भावः। ततः अग्रे कथयति व्याख्याता अन्यानपि कांश्चन विचारान् अत्र प्रस्तौति। ननु प्रतिपदोक्तत्वात् यदादिभिः साहचर्याच्च निपातस्यैव यच्छब्दस्य ग्रहणं स्यादिति चेत् सत्यं। नाम लक्षणप्रयुक्तयोः प्रतिपदोक्तस्यैव ग्रहणम् इति एकं कारणं। यदादिभिः साहचर्याच्च यदा इत्येते अन्ये ये सन्ति तैः साहचर्यं वर्तते। वस्तुतः निपातेर्यद्यदि हन्त यदा तु नास्ति सूत्रे, यद्यादयः इति वा वक्तव्यं व्याख्यात्र। यदि इत्यादयः अन्येपि निपाताः एव खलु पठिताः वर्तन्ते खलु। अतः किं कथयति निपातस्य एव यच्छब्दस्य ग्रहणं स्यादिति चेत् सत्यं। कथयति एतदेव ज्ञापयति अस्मिन् प्रकरणे नेदमुभयं व्यवस्थापकमिति। नाम एतद्द्वयमपि अत्र व्यवस्थापकं नास्ति। किं लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्यैव ग्रहणमिति, अपि च साहचर्यवशात् च निपातस्य एव ग्रहणम् इति यद् व्यवस्था क्रियते तदर्थम् एतद्वयं व्यवस्थापकं नास्ति। तस्य किं फलं तद्गते तेन यावद्यथाभ्याम् इत्यत्र यत्तदेभ्यः परिमाणेवतुपिति व्युत्पादितस्यापि लाक्षणिकसन्निपातस्यापि ग्रहणं भवति। सम्यक्। तस्य नाम अतः सर्वात्मनप्रवृत्ते निपाताः एव गृह्यन्ते इति नास्ति। सम्यक्। तद् यावद्यथाभ्याम् इत्यत्र
इतोपि स्फुटीभविष्यति विषयः। उदाहरति अपि, कथयति अग्रे, यावत् स्तोतृभ्यः अरदो गृणानाः इति। अत्रादरे इत्यटस्वरेण आद्युदात्तम्, अत्यादरे इति अट्स्वरेण आद्युदात्तता प्रकृते वर्तते इति। युक्तग्रहणं किम्? इदानीम् अग्रे विचारं करोतु। तत्र सूत्रे मूले एव युक्तग्रहणं खलु दृश्यते। तत् कुतः कृतम् अस्ति इति कथयति। अन्यान्विते मा भूत् इति। यत्र क्वचते मनो यज्ञं दधत उत्तरम् इह। यत्र इत्यस्य उत्तरम् इत्यनेन साक्षात् सम्बन्धः, नाम अन्यत्र सम्बन्धः वर्तते, क्रियया सम्बन्धः नास्ति इति कृत्वा प्रकृते तत्र अयं निषेधः न प्रवर्तते। एतदर्थं युक्तग्रहणं कृतं वर्तते। सम्यक्। दधधारणे अनुदात्तेत् क्व दधते इत्यत्र धारणार्थकः धातुः अस्ति, अनुदात्तेत् वर्तते, धातुं परिचाययते। तस्य धातोः परिचयेन स्वरव्यवस्था अत्र यथा ज्ञातुं शक्यते, तदर्थं धातोः परिचयं कुर्वन् अस्ति व्याख्याता। यद्यपि मूले अनुक्ताः एते विचाराः, परन्तु प्रकृते तु उक्ताः एव इति कृत्वा अत्र एतेषाम् ईषच्चिन्तनेन विचाराणाम् अवगमनं न तथा दुष्करं, सुकरमेव स्यात् इति अहं चिन्तयामि। इति एतावान् विशेषः निपातेर्यद्यदिहन्तेत्यादिसूत्रे भवति। समीचीनम्। इदानीं वयम् अग्रिमं सूत्रं पठामः। व्याख्याता अग्रिमसूत्रं प्रति इङ्गितं करोति, कथयति नः प्रत्या, मूले सूत्रं पश्यामश्चेत् सूत्रम् इत्थं भवति, नः प्रत्यारम्भे इति। तत्र नः इति यत् पदं वर्तते तद् प्रथमाविभक्तेः, प्रथमनाम अव्ययं वस्तुतः। तत् अव्ययानामपि सुबन्तत्वं तु भवत्येव खलु, परन्तु तत्र क्वचित् निश्चयेन अयमेव सुप् इति सर्वात्मना वक्तुं न शक्यते। यतः सदृशं भवति सर्वेषु वचनेषु, सर्वासु विभक्तिषु इति अव्ययलक्षणं वयं जानीमः एव। प्रत्यारम्भे इति तु सप्तम्यन्तं भवति, सप्तमी विभक्तेः एकवचनान्तं भवति। तत्र प्रकृतसूत्रं प्रति न लुट् इत्यतः न इति अनुवर्तते, यथा गतसूत्रेपि तस्यैव अनुवर्तनं दृष्टं खलु। पुनः तिङ् इत्यतः तिङ् इत्यनुवर्तते। ततश्च अनुदात्तं सर्वमपादादौ इति सूत्रम् अनुवर्तते। ततः पदात् पदस्य इति अधिकारद्वयं चापि अत्र सम्बध्यते। तत्र सूत्रस्य अर्थः द्रष्टव्यः। मूले पश्यामश्चेत् तत्र कथयति न हेत्यनेन युक्तं तिङन्तं नानुदात्तं। नः इति अव्ययं किञ्चन वर्तते, तेन युक्तं यत् तिङन्तं वर्तते। नाम यस्मिन् वाक्ये नः इत्यनेन सह योगः भवति, तस्मिन् वाक्ये विद्यमानं यत् तिङन्तं पदं, सम्यक्, तिङन्तं नानुदात्तं, तत् अनुदात्तं न भवति इति। सम्यक्। प्रतिषेधयुक्तः आरम्भः प्रत्यारम्भः, एवं खलु। उदाहरणं तु द्रक्ष्यामः, परन्तु ततः पूर्वं कोऽयं प्रत्यारम्भः, आरम्भः तु ज्ञायते, परन्तु प्रत्यारम्भः इत्येतस्य अर्थः कः इति चेत् तत्र कथ्यते प्रतिषेधयुक्तः आरम्भः प्रत्यारम्भः। प्रति यत्र प्रतिषेधार्थे प्रयुक्तः वर्तते, अतः तादृशः आरम्भः यत्र प्रतिषेधविषयोऽपि अस्ति इति, सः प्रत्यारम्भः इत्युच्यते। सम्यक्। व्याख्याता कथयति नः शब्दो निपातसमुदायो निषेधे वर्तते। एकः न इति निपातः वर्तते,
आपाराः ह इति निपातः वर्तते। अनयोः द्वयोः निपातयोः समुदायः अयं नः इति वर्तते। अयमपि निषेधार्थे एव वर्तते इति भावः। सम्यक् उदाह्रियते। नः भोक्ष्यसे इति तत्र उदाहरणमस्ति खलु, नः भोक्ष्यसे। अत्र प्रतिषेधयुक्तः आरम्भः वर्तते। तत्र आदौ व्याख्याता कथयति अदुपदेशात् परत्वात् सः इत्यस्य निघातः। परत्वात् स इत्यस्य निघातः। से इति यद् वर्तते क्व भोक्ष्यसे इति इत्यस्य निघातः स्य प्रत्ययस्वरेण मध्योदात्तं पदं। सम्यक् नाम तत्र अदुपदेशात् परत्वात् इति उक्तवान् खलु, नाम तास्य अनुदात्तेन दुतुपदेशात् इत्यादि सूत्रं पठितं खलु। से इत्यस्य अनुदात्तता भवति। भो इति इत्यत्र विद्यमानः ओकारः अनुदात्तं पदमेकवर्जमित्यनेन अनुदात्ततां भजते। ततः उदात्तात् परतः अनुदात्तविधानम् उदात्तात् अनुदात्तस्य स्वरितः इत्यनेन स्वरितत्वं भवति। भो इत्यत्र विद्यमानः ओकारः अनुदात्तः, ततः क्ष्य इत्यत्र विद्यमानः अकारः उदात्तः, अपि च से इत्यत्र विद्यमानः एकारः अन्ततः स्वरितः अत्र लभ्यते इति भावः। सम्यक् उदाहरणस्य अर्थविवरणं करोति ग्रन्थकारः, व्याख्याता किं वदति, पूर्वं भुङ्क्ष्व इत्युक्ते, भुङ्क्ष्व नाम खाद इत्युक्ते पुनः क्रोधेन अपहासेन वा पुनः पुनः प्रतिषेधे उक्ते पृच्छति भोजनं करिष्यति स एवम् उच्यते। पृच्छति नाम भोजनं करिष्यति स एवम् उच्यते। नाम तत्र न भोक्ष्यसे, पूर्वं तत्र निषेधः क्रियते, पूर्वं तत्र उच्यते सम्यक्तया खाद भोः इति आदेशः एव क्रियते। पुनः भुङ्क्षु इति उक्त्वा तत्र निषेधः क्रियते। पुनः आवेशेन वा उपहासपूर्वकतया वा प्रतिषेधः यत्र विवक्षितः भवति अथवा कर्तुम् इष्टः भवति तत्र उच्यते न भोक्ष्यसे इति। अतः तादृशः अत्र प्रत्यारम्भविषयः भवति। तादृशे प्रत्यारम्भे गम्यमाने एव प्रकृते तिङ् इत्यनेन प्राप्ता या सर्वानुदात्तता सा न भवति, अपि तु यथा अधुनैव व्याख्यायाम् अथवा अस्माभिः अधुनैव यथा अत्र स्वरव्यवस्था उक्ता तथैव अत्र अवगन्तव्या भवति। सम्यक् प्रत्यारम्भे किं नः वै तस्मिन् लोके दक्षिणमिच्छन्ति इत्यस्ति। अत्र प्रत्यारम्भविषयः नास्ति। नः वा नः वै तस्मिन् वै तस्मिन् इति पृथक् पृथक् अस्ति। वा एतस्मिन् इति नास्ति, वै तस्मिन् इति अस्ति। तद् व्याख्याता कथयति पश्यन्तु। तस्मिन् शब्दः फिट् स्वरेण आद्युदात्तः, लोकशब्दः पचाद्यजन्तत्वात् अन्तोदात्तः, दक्षिणशब्दः स्वाङ्गशिटामदन्तानाम् इति षिट्त्वात् आद्युदात्तः। आद्युदात्तः भवति चेत् अन्येषां तत्र अनुदात्तता भवति। अपि च किं दक्षिणम् इच्छन्ति, तर्हि तत्र इच्छन्ति इति यद् वर्तते तस्य तदेव नाम तत्र तिङ् इत्यनेन सर्वानुदात्तता एव भवति। तिङ् इत्येतस्य प्रकृतिनिषेधः न भवति इति भावः। एतदर्थं प्रत्यारम्भे इत्युक्तं, प्रत्यारम्भः प्रकृते नास्ति इति। समीचीनं। ततः अग्रिमम् उदाहरणम् अधुना पश्यामः। सूत्रं भवति सत्यं प्रश्ने इति। सत्यमिति प्रथमाविभक्तेः तत्र एकवचनान्तं पदं भवति। प्रश्ने इति सप्तम्यन्तं नाम सप्तमी विभक्तेः एकवचनान्तं पदं भवति। तत्र नलुटु इत्यतः न इत्यनुवर्तते, किञ्च तिङ् इत्यतः तिङ् इत्यनुवर्तते। अनुदात्तं सर्वमपादादौ इति समग्रमपि सूत्रमत्र सम्बध्यते।
पदात् पदस्य इति च अत्र सम्बध्यते। सूत्रस्य अर्थः द्रष्टव्यः। मूलकारेण सूत्रार्थः स्पष्टतया उक्तः वर्तते। सत्ययुक्तं तिङन्तं नानुदात्तं प्रश्ने। नाम तादृशं तिङन्तं पदं यत् सत्ययुक्तं भवति, सत्यमिति पदेन युक्तं भवति, तत् अनुदात्ततां न भजते खलु। प्रश्ने तत्र प्रश्नः गम्यमानः भवेत् इत्यस्ति। सत्यं भोक्ष्यसे इति प्रश्नः वस्तुतः उदाह्रियते खलु। प्रश्नः अत्र वर्तते, नाम यथा कोऽपि भक्षणाय आगतः, अस्माभिः तस्मै किञ्चन भक्षणदानात् पूर्वं कदाचित् प्रसङ्गवशात् प्रश्नः क्रियते, सत्यं भोक्ष्यसे, नाम भक्षणं करिष्यते वा त्वया इति। अतः तादृशे अस्मिन् प्रसङ्गे तत्र सत्यम् इत्येतस्य प्रयोगः अपि प्रकृते वर्तते। किञ्च भोक्ष्यसे इति तिङन्तं पदमपि अत्र वर्तते। अतः तिङः इत्यनेन प्राप्तः यः निघातः, सः निघातः सत्यं प्रश्ने इत्यनेन प्रकृते निषिध्यते। समीचीनं। व्याख्याता कथयति, इदं मध्योदात्तं किं भोक्ष्यसे इति। तत्र धातुः भवति खलु भक्षणार्थकः, भुज इति। ततः नाम सः धातोः अनन्तरं तत्र लकारः विहितः वर्तते, ततः स्य इति विकरणप्रत्ययः विहितः वर्तते। प्रत्ययस्वरेण विकरणप्रत्ययः यः वर्तते सः उदात्तः वर्तते। तास्यनुदात्तेन गितदुपदेशाल्लसार्वधातुकमनुदात्तमन्यमनोः इत्यनेन सूत्रेण से इत्यस्य अनुदात्तत्वं भवति। भो इत्येतस्य शेषनिघातत्वात् अनुदात्तता भवति। ततः उदात्तादनुदात्तस्य स्वरितः इत्यनेन स्वरितविधानं भवति। से इत्यत्र विद्यमानः एकारः अन्ततः स्वरितः लभ्यते। यद्ययन् निषेधः न स्यात् तर्हि तत्र निघातः प्रवर्तते स्म, नाम सर्वोऽपि अनुदात्तः भवति स्म, यस्तु नेष्यते। सम्यक्। दलकृत्यम् उच्यते मूले प्रश्ने, किं सत्यमिद्वा उतं वयमिन्द्रं स्तवाम इति अस्ति। सम्यक्। प्रकृते सत्यम् इत्येतस्य पदस्य उपस्थितिः वाक्ये अस्ति, नाम सत्यमिति पदेन योगः प्रकृते अस्ति। तथापि अत्र प्रश्नार्थः गम्यमानः नास्ति। प्रश्नार्थः नास्ति इति कृत्वा प्रकृते तिङः इत्येतस्य निषेधः न प्रवर्तते। अतिङन्तात् परतः तत्र तिङन्तं स्तवाम इति यद्वर्तते तत्र सर्वानुदात्तता भवत्येव, निघातः भवत्येव इति भावः। समीचीनम्। इति एतावान् विशेषः अस्मिन् सूत्रे भवति। इदानीं वयं निघातनिषेधप्रकरणे अस्मिन् अग्रिमं सूत्रं पठामः। तत्सूत्रं प्रति व्याख्याता इङ्गितं करोति, अङ्गा। मूले समग्रं सूत्रं पश्यामश्चेत् तत् समग्रं सूत्रम् इत्थं भवति, अङ्गाप्रातिलोम्ये इति। तत्र सूत्रस्य पदपरिचयः द्रष्टव्यः। प्रथमं पदम् अङ्ग इति भवति। इदं निपातभूतं नाम अव्ययभूतं भवति। अव्ययेषु इदं परिगण्यते।
द्वितीयं पदं भवति अप्रातिलोम्ये इति सप्तम्यन्तं भवति। प्रतिलोम्नः भावः प्रातिलोम्यं, न प्रातिलोम्यं, अप्रातिलोम्यं, तस्मिन् अप्रातिलोम्ये न तत्पुरुषसमासो भवति। न लुट् इत्यतः न इत्यनुवर्तते। अनुदात्तं सर्वमपादादौ इति अधिकारः पदात् पदस्य इति चाधिकारः अत्र सम्बध्यते। सूत्रस्य अर्थः द्रष्टव्यः। मूले पश्यन्तु, अङ्ग इत्यनेन युक्तं तिङन्तं नानुदात्तं। युक्तम् इत्येतस्य अर्थं वयं जानीमः, नाम तेन निर्दिष्टेन शब्देन योगः कृतः भवेत् तिङन्तेन सह। तिङन्तं यस्मिन् वाक्ये भवति तस्मिन् वाक्ये तिङन्तात् पूर्वं वा परतः वा। सम्यक्। किमुच्यते? अङ्ग इत्यनेन युक्तं यत् तिङन्तं तन्नानुदात्तं, परन्तु अप्रातिलोम्यार्थोऽपि तत्र गम्यमानः स्यात्। तत् अप्रातिलोम्यार्थविषये व्याख्याता अपि कथयन्नस्ति, प्रत्युदाहरणे इतोपि सः विषयः स्फुटो भविष्यति। कथयति, व्याख्याता कथयति, प्रातिलोम्यं प्रतिकूलकारित्वं, ततः अन्यत् अभिमतकारित्वम् अप्रातिलोम्यम्, एवञ्च आनुलोम्यम् इति वक्तव्यम्। अप्रातिलोम्यं नाम आनुलोम्यम् इति भवति। समीचीनं। प्रातिलोम्यं नाम एकप्रकारेण प्रतिकूलताभावः, प्रतिकूलतासदृशः भावः। आनुलोम्यं तद् वैपरीत्यं भजते। व्याख्याता कथयति, अङ्गशब्दः उदाहरणे अनुज्ञायां प्रत्युदाहरणे त्वमर्थे प्रयुक्तः वर्तते इति भावः। अङ्गकुर्विति मूले उदाहरणं दत्तं खलु, अङ्गकुरु। तर्हि अत्र अङ्ग इति शब्देन योगः वर्तते। कुरु इति तिङन्तं पदं वर्तते। तिङतिङः इत्यनेन सूत्रेण तत्र सर्वानुदात्तता प्राप्ता, परन्तु अङ्गाप्रातिलोम्ये इत्यनेन निषेधः भवति। तत्र कुरु इत्यत्र कृधातोः तत्र नाम अत्र कुरु इति क्रियापदे उ इति विकरणप्रत्ययः भवति, स च उदात्तः। सम्यक्। अतः कुरु इति शब्दः अन्तोदात्तः भवति। अनुदात्तं पदमेकवर्जम् इत्यनेन शेषनिघातः भवति। ककारात् परतः विद्यमानः उकारः अत्र अनुदात्तः सम्पद्यते। व्याख्याता अपि अत्र कथयन्नस्ति, समग्रां प्रक्रियां कथयन्नस्ति। पश्यामः। करोतेर्लोणमध्यमपुरुषैकवचनं सिपु, तस्य सेर्ह्यपिच्च इति हिरादेशः, तनादिकृञ्भ्य उः सार्वधातुके इति करोतेर्गुणः, सार्वधातुकारधातु इति करोतेर्गुणः, अतुत्सार्वधातुके इत्युत्वम्, उतश्च प्रत्ययादसंयोगपूर्वात् इति हेर्लुकु, कुर्विति कुर्विति प्रत्ययस्वरेण अन्तोदात्तम्, कुर्वित्युप्रत्ययस्वरेण नाम उप्रत्ययः प्रकृते वर्तते, उप्रत्ययस्वरद्वारा अन्तोदात्तता प्रकृते भवति इति भावः। समीचीनम्। इदम् उदाहरणं। प्रत्युदाहरणविचारः अग्रे क्रियमाणः वर्तते ग्रन्थकारेण। पश्यामः। व्याख्यात्रा प्रत्युदाहरणविचारः न क्रियते। अप्रातिलोम्ये किम्? अङ्गकूजसि वृषल, इदानीं ज्ञास्यसि जाल्म, अनभिप्रेतमसौ कुर्वन् प्रतिलोमो भवति। नाम अनभिप्रेतं यद् अभिप्रेतं न भवति तादृशम् अनभिप्रेतं कुर्वन् असौ कः? वृषलः अथवा जाल्मः कश्चन वर्तते, एवं खलु? तत् कुर्वन् अस्ति। अतः प्रकृते अप्रातिलोम्यावस्था नास्ति, प्रातिलोम्यावस्था वर्तते। नाम वृषलस्य कूजनं नापेक्षितं कस्मिंश्चित् प्रसङ्गे क्वचित्,
तथापि कूजसि त्वं धूर्ता वृषदा इदानीं ज्ञास्यसि जाल्मा नाम कूजनं कृतवान् खलु तिष्ठ अधुना ज्ञास्यसि। अतः प्रकृते प्रातिलोम्यत्वं प्रातिलोम्यप्रसङ्गः प्रकृते वर्तते, अप्रातिलोम्यता अत्र नास्ति। अतः कृत्वा प्रकृते अङ्ग इत्येतस्मात् परतः कूजसि इत्यस्य तिङ् इत्यनेन निघातः भवत्येव। एवमेव इदानीं ज्ञास्यसि जाल्म इत्यत्र इदानीम् इत्येतस्मात् परतः ज्ञास्यसि इत्येतस्यापि निघातः भवत्येव इति भावः। समीचीनम् इति एतावान् विशेषः अस्मिन् सूत्रे भवति। इदानीं वयम् अग्रिमं सूत्रं पठामः। मूले व्याख्यायाञ्च सूत्रमग्रे दृश्यते। हि च अत्र हि इति अव्ययपदं भवति। सम्यक् च इति अपि अव्ययपदमेव भवति। सम्यक् अङ्गाप्रातिलोम्ये इत्यतः अप्रातिलोम्य इत्यनुवर्तते, नलुट् इत्यतः न इत्यनुवर्तते, तिङ् इत्यतः तिङ् इत्यनुवर्तते, अनुदात्तं सर्वमपादादौ इति पदात् पदस्य इति एतदधिकारद्वयञ्च अत्र अनुवर्तते। तदेव व्याख्याता स्पष्टतायै कथयति। अत्रापि अप्रातिलोम्येति सम्बध्यते इति। अप्रातिलोम्यस्य सम्बन्धः प्रकृतेऽपि वर्तते। सम्यक् कसूत्रार्थः मूले द्रष्टव्यं। हि युक्तं तिङन्तं नानुदात्तं। हि इत्यनेन युक्तं यत् तिङन्तपदं वर्तते तत् अनुदात्तं न भवति। न तिङन्तिङः इत्यनेन प्राप्ता अनुदात्तता प्रकृते न भवति इति भावः। आहिष्मायाति आहिष्मेति व्याख्याता कथयति स्म शब्दः निपातोऽपि चादित्वात् अनुदात्तः दीर्घत्वं च छान्दसं क्व श्मा इत्यत्र मकारात् परतः यः अकारः तस्य दीर्घत्वं यद् वर्तते तत् छान्दसं वैदिकं वर्तते। सम्यक् षत्वं च जातं वर्तते, सकारस्य षत्वं जातं वर्तते। इदम् अप्रातिलोम्ये एव वर्तते। अतः प्रकृते हि इत्येतस्य योगः वर्तते। श्मा इति अतिङन्तात् परतः याति इति क्रियापदं वर्तते। तस्य तिङन्तिङः इत्यनेन नाम सर्वानुदात्तता प्राप्ता, परन्तु धातोः इत्यनेन विहितः उदात्तः एव प्रकृते भवति। सम्यक् नाम या इत्यत्र विद्यमानः आकारः उदात्तः भवति, ततः ति इति तु अनुदात्तः भवत्येव। अतः नाम या एतस्मात् परतः अनुदात्तौ सुप्पितौ इत्यनेन विहितः यः ति इति अनुदात्तः भवति तस्य उदात्तादनुदात्तस्य स्वरितः इत्यनेन स्वरितत्वं भवति इति भावः। अतः एव तत्र पुस्तके अपि स्वरितचिह्नं स्पष्टतया अस्माभिः द्रष्टुं शक्यते। अग्रे आहिरुहन्तम् इत्यस्ति। आहिरुहन्तं क्वचिदत्र रुहतम् इति पाठः दृश्यते, वस्तुतः रुहतम् इत्येव स्यात्। एवं खलु, यद् शत्रन्तं नास्ति तत्र तिङन्तम् अपेक्षितं, न तु शत्रन्तम्। एवं खलु, तर्हि रुहतम् इत्यत्र द्विवचने प्रयोगः भवति, तत्स्थाने तमादेशः भवति। तत्र धातोः तु धातोः इत्यनेन धातुस्वरः भवति उदात्तः। तम् इत्यत्र विद्यमानः यः आकारः तस्य तास्यनुदात्तेन ङितुपदेशाल्लसार्वधातुमनिमो इत्यनेन अनुदात्तः भवति। श अत्र विकरणप्रत्ययः भवति, सः उदात्तः भवति। अतः उदात्तादनुदात्तस्य स्वरितः इत्यनेन तम् इत्यत्र तकारात् परतः विद्यमानः अकारः स्वरितः भवति। सम्यक् इति। ततः उच्यते, व्याख्याता किं कथयति पश्यामः। प्रातिलोम्ये तु इमानि अत्र उदाहरणद्वयं यत् प्रतिपादितं तद् अप्रातिलोम्ये अस्ति। प्रातिलोम्ये कथयति, प्रातिलोम्ये तु हि कूजवृषला उदाहरणे
हि शब्दः अवधारणे हेतौ वा, हि शब्दः अवधारणार्थकोऽपि भवति हेतौ अपि भवति। स च प्रत्युदाहरणे त्वमर्थे, स एव प्रत्युदाहरणे त्वमर्थे भवति इति भावः। सम्यक्। इति एतावान् विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रमधुना वयं पठामः। अग्रिमसूत्रं प्रति व्याख्याता इङ्गितं करोति। छन्दस्य, तत्र मूलं पश्यामश्चेत् मूले सूत्रं भवति छन्दस्यनेकमपि साकाङ्क्षम् इति। सूत्रस्य पदविभागः आदौ द्रष्टव्यः। तत्र छन्दसि इति सप्तमी विभक्तेः एकवचनं भवति। छन्दस् इति शब्दस्य अनेकम् इति प्रथमा विभक्तेः एकवचनान्तं भवति। अपि इति अव्ययं भवति। साकाङ्क्षम् इत्यपि तत्र प्रथमा विभक्तेः एकवचनान्तं भवति। न एकम् अनेकं नैतत्पुरुषो भवति। आकाङ्क्षया सह वर्तते साकाङ्क्षं बहुव्रीहिः भवति। हि च इत्यतः हि इत्यनुवर्तते, न लुट् इत्यतः लुट् इत्यनुवर्तते, तिङन्तिङः इत्यतः तिङ् इत्यनुवर्तते। अनुदात्तं सर्वमपादादौ पदात् पदस्य एते च अधिकाराः अत्र सम्पद्यन्ते। सम्यक्। व्याख्याता कथयति अपिशब्दात् एकम्, अपिशब्दात् एकमपि गृह्यते इति। आदौ सूत्रार्थं पश्यामः। मूले पश्यामः हि इत्यनेन युक्तं, हि इत्यनेन युक्तं साकाङ्क्षम् अनेकमपि न अनुदात्तम् इति। पदात् परतः अथवा उत्तरतः हि शब्देन युक्तम् अनेकं तिङन्तम् अपि यदि भवति, एकस्य तिङन्तस्य विषये एतावता अस्माभिः पूर्वं दृष्टम्, अनेकमपि यदि भवति तदापि तस्य अनेकस्यापि तिङन्तस्य सर्वानुदात्तता न भवति छन्दसि वेदविषये गम्यमाने इति भावः। अपिशब्दात् एकस्यापि ग्रहणं भवति, तर्हि छन्दसि एकस्य न भवति इति न शङ्कनीयम्, एकस्यापि ग्रहणं भवति। अपिशब्दात् एकस्यापि अर्थः अत्र लभ्यते इति भावः। सम्यक् इति अस्ति। ततः तत्रानेकमुदाहरति इति कथयति। अनृतं हीति मूले उदाहरणं द्रष्टव्यं। किमुक्तम्? अनृतं हिमत्तो वदति पाप्मा चैनं युनाति। अत्र अस्मिन् वाक्ये हि इत्यनेन योगः तु अस्ति एव। ततश्च मत्तः, क्षन्तव्यं, वदति इति एकं क्रियापदं, युनाति इति अपरञ्च क्रियापदं प्रकृते वर्तते एव। क्रियापदद्वयमपि प्रकृते अतिङन्तात् परतः वर्तते। वदति इति मत्तः इति अतिङन्तात् परतः वर्तते। युनाति इति एनम् इति अतिङन्तात् परतः वर्तते। सम्यक्। अतः प्रकृते तत्र तिङतिङः इत्यनेन सर्वानुदात्तता प्राप्ता भवति, परन्तु प्रकृतसूत्रेण तस्याः सर्वानुदात्ततायाः निषेधः क्रियते इति भावः। सम्यक्। अतः तत्र कथयति हिर्यत इत्यर्थे। समीचीनम्। यतः इति अव्ययं भवति खलु, तस्य प्रत्ययान्तं, तस्मिन् अर्थे अत्र हिः इति प्रयुज्यते। सम्यक्। यस्माद् अयं मत्तः अनृतं वदति ततः पाप्मा, पापम् एनं युनाति, अनृतवत् अनदोषेण युज्यते इति तात्पर्यार्थः।
तथा न अमृतवदनदोषेण युज्यते इति तात्पर्यार्थः। समीचीनम्। एवं खलु। अतः प्रकृते तदेव यथा यथं तिङ्गतिङ्गः इत्यनेन सर्वानुदात्तता या प्राप्ता सा अत्र निषिद्धः भवति इत्युक्तमेव। वदति इत्यत्र तदेव वदधातुः शप् विकरणप्रत्ययः पुनः तिपिति विकरणप्रत्ययः भवति। तत्र अनुदात्तौ सुप्पितौ इत्यनेन शप् इति अनुदात्तः भवति। पुनश्च तत्र उदात्तादनुदात्तस्य स्वरितः न ति इत्यत्र अयमपि विद्यमानः अनुदात्तः एव भवति। एवम् उदात्तादनुदात्तस्य स्वरितः इत्यनेन शपः अकारः अत्र स्वरितः भवति। युनाति इत्यत्र श्ना इति विकरणप्रत्ययः भवति, ततः शेषनिघातः भवति। ततः यु इति अपि च ति इति अनुदात्तौ सुप्पितौ इत्यनेन अनुदात्तभूतं भवति। उदात्तादनुदात्तस्य स्वरितः इत्यनेन स्वरितविधानमपि अत्र भवति। एवं खलु। अग्रे कथयति मूले तु उक्तवान् तिङन्तद्वयमपि न निहन्यते। द्वयोः तिङन्तयोः अपि अत्र निघातः न भवति। स तु विषयः स्पष्टः अस्ति एव। एकस्य उदाहरणं मूले न प्रदत्तं, परन्तु ग्रन्थकारः एकस्य उदाहरणमादाय चिन्तनं कुर्वन् अस्ति। कथयति अग्निर्हि पूर्वम् उदजयत् तमिन्द्रः अनुदजयत्। एवं खलु। अत्र एकम् अजयत् इत्याद्युदात्तं परं निहतम्। अत्र हेतुहेतुमद्भावस्य द्योतकः हिः इत्यनेकमपि तिङन्तं हि युक्तं भवति। अत्र पूर्वेण सर्वस्य निघातप्रतिषेधे प्राप्ते क्वचिद् अनेकस्य क्वचिदेकस्य यथा स्यादिति वचनं। तत्र छन्दसि दृष्टानुविधानाद् यथा प्रयोगं व्यवस्था अवगन्तव्या इति भावः। इति एतावान् विशेषः अस्मिन् सूत्रे प्रकृते भवति। छन्दसि एकस्य तिङन्तस्य यद्यपि चर्चा मूले न कृता वर्तते, व्याख्यायां कृता वर्तते, सा च यथामति अस्माभिः शक्या अवगन्तुं। समीचीनम्। अग्रिमं सूत्रम् अधुना वयं पश्यामः। व्याख्याता अग्रिमसूत्रं प्रति इङ्गितं कुर्वन् कथयति यावद्यथा। मूले पश्यामश्चेत् यावद्यथाभ्याम् इति भवति सूत्रम्। अत्र यावद्यथाभ्याम् इति एकपदात्मकमेव सूत्रं भवति। पञ्चमी विभक्तेः द्विवचनान्तम् इदं सूत्रं भवति। यावत् च यथा च। अनयोः अत्र इतरेतर योगद्वन्द्वः भवति। यावद्यथौ इति वक्तुं शक्यते। ताभ्यां यावद्यथाभ्यां। यावद्यथौ इति तद् प्रकृतिवत् अनुकरणं विधाय प्रयोगः व्याकरणप्रक्रियायाः निर्वाहाय कर्तुं शक्यते। अन्यथा यथा इति अव्ययम् इति तु प्रसिद्धम् अस्ति एव। प्रकृते नलुट् इत्यतः न, ततश्च तिङतिङः इत्यतः तिङ्, अनुदात्तं सर्वमपादादौ पदात् पदस्य, एते अधिकाराः अत्र लभ्यन्ते। समीचीनम्। सूत्रार्थः द्रष्टव्यः। तत्र मूले कथयति आभ्यां युक्तं तिङन्तं नानुदात्तं। कथयति इयं तृतीया न पञ्चमी इत्याह। एवमेवं मया पञ्चमी यद्युक्तं तर्हि सः दोषः। तृतीया विभक्तेः द्विवचने अपि एतदेव खलु भवति यावद्यथाभ्याम् इति। सम्यक्। कथयति इयं तृतीया न, नाम एषा तृतीया विभक्तिः नास्ति, पञ्चमी, परन्तु एषा पञ्चमी विभक्तिः अस्ति इति भावः। इत्यस्ति। आभ्यां युक्तं तिङन्तं नानुदात्तम् इति। तर्हि विषयः स्पष्टः अस्ति, सूत्रार्थः स्पष्टः अस्ति एव। उदाहरणं पश्यामः। यथा चित्कण्वम् आवतम् इति।
अत्र उदाहरणचर्चातः पूर्वं कांश्चन विषयान् व्याख्याता कथयन्नस्ति, तान् पश्यामः सकृत्। किं कथयति? तृतीया अस्ति इत्युक्तं खलु, नाम अत्र तृतीया अस्ति, पञ्चमी तु नास्ति। तेन परभूतयोरपि भवति। सम्यक्, नाम योगः आभ्यां वर्तते चेत् सः योगः पूर्वं वा भवति तिङन्तात्, परतः वा भवति तिङन्तात्, क्लेशो नास्ति। सम्यक्, परभूतयोरपि भवति। देवदत्तः पचति यावत् इति यावत् शब्दः निपातश्च अनिपातश्च गृह्यते। निपातेर्यद्यदि इत्यत्र ज्ञापितत्वात्, तत्र ज्ञापकम् अस्माभिः सुष्ठु विचारितमासीत्, भवन्तः स्मरेयुः। आद्यः साकल्ये, नाम निपातः अस्ति चेत् साकल्ये द्वितीयः परिमाणोपाधिकः वतुप्रत्ययान्तः। कः? अयमेव यावत् इति शब्दः। यथा शब्दः योग्यतादिषु, तत्र अस्माभिः अव्ययं विभक्तिसमयसमृद्धि इत्यत्रापि यथार्थाः सम्यक् पठिताः खलु, योग्यतादिषु भवति। अधुना क्रियापदविषये चिन्तनं करोति। आवतम् इति यथा यथा चित्कण्वम् आवतम् इति कथयति। अवतेर्लोण् मध्यमपुरुषद्विवचनं किम्? आवतम् इति अवधातोः वर्तते। सम्यक्, तर्हि प्रकृते तदेव, नाम तिङतिङः इत्यनेन अतिङन्तात् परतः आवतम् इति तिङन्तस्य शेषनिघः, तत्र निघातः, सर्वानुदात्तता प्राप्ता, निघातः प्राप्तः, परन्तु प्रकृतसूत्रेण निषेधः कृतः। आ इत्यत्र धातुस्वरेण उदात्तः वर्तते। व इत्यत्र विद्यमानः यः अकारः अस्ति सः शब्रूपः वर्तते इति कृत्वा अनुदात्तो सुप्पितो इत्यनेन तस्य अनुदात्तता भवति। तम् इत्यत्र यः अकारः तस्य तास्यनुदात्तिङ्गितुपदेशार्लसार्वधातुकनुदात्तमन्योः इत्यनेन अनुदात्तता भवति। ततः उदात्तादनुदात्तस्वरित इत्यनेन स्वरितत्वं भवति। ततः स्वरितात् संहितायाम् अनुदात्तानाम् इत्यनेन प्रचयः च अत्र अवगन्तव्यः। सम्यक्, यावत् शब्दस्य उदाहरणं मूले प्रदत्तं न दृश्यते, व्याख्याता तु चर्चां करोति, नाम उपस्थापयन्नस्ति उदाहरणं। व्याख्याता कथयति यावत् शब्दोदाहरणं तु यावत् भुङ्क्ते देवदत्तः इति अस्ति। सम्यक्, तत्र आम्, यावदित्यनेन योगः अस्ति एव, अतः भुङ्क्ते इति यद्वर्तते तस्य तिङतिङः इत्यनेन सर्वानुदात्तता या प्राप्ता, तस्याः सर्वानुदात्ततायाः निषेधः क्रियते इति भावः। एवं खलु। पचति यावदिति इदमपि उदाहरणं भवति। यावत् स्तोत्रिभ्यो रदो गृणानाः इति रदविलेखने लिङि लङि सिपि अट्स्वरेण अट् सिपि अट् अट्स्वरेण अद्युदात्तः, लुङ् लङ् लृङ् षडुदात्तः इति खलु। अतः पूर्वमपि एषः विषयः आगतः, तत्रापि एवम् उदात्तता अवगन्तव्या इति भावः। समीचीनम् इति यावत् शब्दयोगे अपि अत्र उदाहरणमेकं प्रदत्तम्। समीचीनम्। ततः अग्रिमं सूत्रम् अधुना अस्माभिः अत्र पठनीयं वर्तते। व्याख्याता अग्रिमसूत्रं प्रति इङ्गितं करोति। कथयति पूजायां, मूले पश्यामश्चेत् सूत्रं भवति पूजायाम् इति। तत्र पूजायाम् इति सप्तमी विभक्तेः एकवचनान्तं पदं भवति। न इति अव्ययं भवति। अनन्तरम् इति प्रथमा विभक्तेः एकवचनान्तं भवति। प्रकृते यावद्यथाभ्याम् इति सूत्रं, तिङदिङः इत्यतः तिङ्, नलुट् इत्यतः न, अनुदात्तं सर्वमपादादौ इति अधिकारः, पदात् पदस्य इत्येतत् सूत्रद्वयञ्च इत्येतत् अधिकारद्वयञ्च अत्र सम्पद्यते। सम्यक्, सूत्रस्य अर्थः द्रष्टव्यः। यावद्यथाभ्यां युक्तम् अनन्तरं तिङन्तं, अनन्तरं नाम अव्यवहितं, यावद्यथाभ्यां युक्तम् अनन्तरं तिङन्तं पूजायां नानुदात्तं, पूजायां गम्यमानायाम् अनुदात्ततां न भजते इति भावः। एवं खलु। पूजा नाम सम्माननं। सम्यक्। व्याख्याता कथयति नानुदात्तमिति, अनुदात्तः एव
भवति अनुदात्तः एव भवति इत्यर्थः। वस्तुतः अत्र पाठभेदः अस्ति। यथा नाम अनुदात्तः एव भवति इत्यर्थः, तथा चेत् मूले नानुदात्तम् इत्यस्ति खलु, तत्र तथा न वक्तव्यं। तत्र किं वक्तव्यं? नाननुदात्तं न अननुदात्तम् इति भावः। न अननुदात्तम् इति वक्तव्यम्। अतः मूले तत्र किञ्चित् पाठः यः अस्ति सः सम्यक् कर्तव्यः इति अहं चिन्तयामि। अतः एव नाम न अननुदात्तः नाम को अर्थः? अनुदात्तः एव इति खलु अर्थः तत्र लभ्यते इति भावः। अनुदात्तः एव भवति इत्यर्थः इत्युच्यते। एवं खलु। नाम निषेधस्य खलु अयं निषेधः। यावद्यथाभ्याम् इति इत्यत्र निषेधः न लुट् इत्यतः तु सम्बध्यते एव। तस्य निषेधस्यापि अयं निषेधः न उक्तस्य अनुदात्तस्य प्रतिप्रसवः अत्र जायते इति भावः। पुनः अत्र अनुदात्तता एव लभ्यते इति अत्र सूक्ष्मा बुद्धिः काचित् कर्तव्या। यावत् पचति शोभनं, पूजार्थः अत्र वर्तते, नाम प्रशंसा सम्माननं सर्वमत्र वर्तते। यावत् एतस्मात् अनन्तरं पचति इति अव्यवहितमपि वर्तते। अतः प्रकृते यावद्यथाभ्याम् इति यः निषेधः प्राप्तः तस्य निषेधस्यापि प्रकृते निषेधः प्रकृतसूत्रेण तत्र कृतः पूजायां नानन्तरम्। अतः सर्वानुदात्तता एव प्रकृते भवति, नाम प्रतिप्रसवः अयं भवति इति भावः। यथा शब्दयोगे तत्र यथा पचति शोभनम्, अत्रापि यथा एतदनन्तरं पचति इति यत् क्रियापदं वर्तते तद् अव्यवहितपरत्वमेव भजते। सम्यक्। अतः प्रकृतेपि तत्र नाम निषेधस्य निषेधः नाम अनुदात्तत्वस्य प्रतिप्रसवः भवति। अतः अत्रापि पचति इति सर्वानुदात्ततां भजते इति भावः। पूजायां किं यावद्भुङ्क्ते खलु, प्रकृते पूजार्थः गम्यमानः नास्ति इति कृत्वा भुङ्क्ते इत्यत्र यावद्यथाभ्याम् इति निषेधः प्रवर्तते एव इति भावः। अतः यथा यथं तत्र तिङ्स्वरः उदात्त अनुदात्तादिकम् अपि च शेषनिघातादिकं यथा यथं पूर्वत् अवगन्तव्यं। भू इत्येतस्य उकारः तत्र अनुदात्तः भवति अन्ततः। ते इत्यत्र विद्यमानः एकारः तु उदात्तः भवति। सम्यक्। अनन्तरं किं? यावद्देवदत्तः पचति शोभनम्, एवं खलु। अतः प्रकृते देवदत्तः इत्यनेन व्यवधानम् अस्ति। मूले कथयति खलु, पूर्वेण अत्र निघातः प्रतिषिध्यते। पूर्वेण नाम यावद्यथाभ्याम् इत्यनेन इति भावः। तत्र व्याख्याता कथयति यावद्देवदत्त इति पूर्वेण अत्र प्रतिषेधो व्यवाये यदि भवति उपसर्गेणैवेति नियमात् अत्र अतिप्रसङ्गाभावे अनन्तरग्रहणं शक्यम् अकर्तुम्। एवं खलु। वस्तुतः अत्र पाठभेदः पङ्क्तौ किञ्चित् द्रष्टव्यः। पूर्वेण अत्र निघातप्रतिषेधो भवति इति एकं वाक्यमत्र कर्तव्यं। ततः वाक्यान्तरं व्यवाये यदि भवति उपसर्गेण एव भवति इति यद् अग्रिमं सूत्रं पठनीयमस्ति अत्र। नाम व्यवाये यदि भवति इत्यतः अत्र वाक्यान्तरं चिन्तनीयमिति चिन्तयामि। व्यवाये यदि भवति उपसर्गेण एव भवति इति नियमात् अत्र अतिप्रसङ्गाभावे अनन्तरग्रहणं शक्यमकर्तुं। नाम अनन्तरग्रहणम् अत्र अग्रिमसूत्रारम्भद्वारा नियमद्वारा एव प्रकृते व्यवाये सति उक्तः विषयः अत्र प्रवृत्तः भवति। अतः प्रकृते नाम अनन्तरग्रहणं प्रकृतसूत्रे नापि क्रियते चेदपि चलति, नाम इष्टसिद्धिः भवति इति भावः। समीचीनम्। आं तर्हि परन्तु अयं तु विषयः स्पष्टः एव। यावद्देवदत्तः पचति इत्यत्र यावदित्यत्र अपि च पचति यावदिति पचति इत्यनयोः मध्ये देवदत्तः इति पदेन व्यवधानमस्ति इति कृत्वा प्रकृते तत्र पचति इत्येतस्य नाम निघातस्य निषेधस्य निषेधो न भवति, अपि तु निघातस्य निषेधः एव भवति। पचति इत्यत्र
तद् पच धातुः इति धातोः इत्यनेन धातुस्वरतां भजते, शप् इति अनुदात्तः भवति, तिप् इति अनुदात्ततां भजते। अतः प्रकृते उदात्तादनुदात्तस्य स्वरितः इत्यस्य तत्र विधानेन पकारात् परतः यः अकारः ततः अनन्तरं चकारात् परतः यः अकारः सः स्वरितः सिद्ध्यति इति भावः। इति एतावान् विशेषः एतत् सूत्रगतः भवति। सम्यक्। इदानीं वयम् अग्रिमं सूत्रम् अत्र पश्यामः। अग्रिमं सूत्रं प्रकृते भवति व्याख्याता इङ्गितं करोति। उपसर्ग मूले पश्यामश्चेत् उपसर्गव्यपेतञ्च इति भवति सूत्रम्। उपसर्गव्यपेतम् इति प्रथमाविभक्तेः एकवचनान्तं भवति। च इति अव्ययपदं भवति। तत्र उपसर्गेण व्यपेतम् उपसर्गव्यपेतम् इति विग्रहः प्रथमपदस्य द्रष्टव्यः। च इति तु अव्ययपदं भवति इत्युक्तमेव। पूजायान्नानन्तरम् इत्यनुवर्तते, यावद्यथाभ्याम् इत्यनुवर्तते, तिङः इत्यतः तिङ्, नलुट् इत्यतः न, अनुदात्तं सर्वमुपादादौ इति पदात् इति पदस्य इति चाधिकारः अत्र सम्बध्यते। समीचीनं। सूत्रस्य अर्थः द्रष्टव्यः। व्याख्याता नाम तत्र मूले स्पष्टत्वान्नोक्तः व्याख्याता सूत्रार्थं कथयन् अस्ति। यावद्यथाभ्यां युक्तम् अनन्तरम् उपसर्गेण व्यवहितं तिङन्तं पूजायां विषये नानुदात्तं। नाम यावद्यथाभ्यां युक्तं भवेत् तत् किं तत्र तिङन्तं पदम् अनन्तरं भवेत् नाम अव्यवहितं भवेत्, परन्तु उपसर्गेण व्यवहितं तु चलति, उपसर्गव्यवधानं चलति, अन्येन केनचन व्यवधानमत्र न स्यात्। तादृशं तिङन्तं पूजायां विषये नानुदात्तं। पूजायां विषये गम्यमाने सति नानुदात्तं नाम तत्र अनुदात्तं न भवति इति अयं निषेधः उच्यते। नानुदात्तं स्यात् इति। तत्र उदाहरणं तु अग्रे वक्ष्यते। ततः पूर्वं केचन विषयाः उच्यमानाः सन्ति। उपसर्गव्यवधानार्थं वचनम्। उपसर्गेण व्यवधानम् अत्र सह्यम् अथवा स्वीकर्तव्यम् इत्येतदर्थमिदं वचनं प्रकृते कृतं वर्तते इति भावः। यावत् प्रपचति शोभनम् इति उदाहरणं। यावत् पचति इत्यनयोः द्वयोः मध्ये प्र इति उपसर्गेण व्यवधानं वर्तते इति कृत्वा प्रकृते तत्र सर्वादौ तिङः इत्यनेन सर्वानुदात्तता प्राप्ता भवति। ततः यावद्यथाभ्याम् इत्यनेन तस्याः निषेधः क्रियते। पुनः निषेधस्य निषेधः पूजायानानन्तरम् इत्यनेन तु कर्तुं न शक्यते। यतः प्र इत्यनेन व्यवधानमस्ति, अतः प्रकृतसूत्रं यद् वर्तते उपसर्गव्यपेतञ्च इत्यनेन क्रियते। उपसर्गस्य व्यवधानमत्र भवत्येव। अतः अनुदात्तता प्रकृते जायते। अत्र व्याख्यायाम् उक्तवान् खलु नानुदात्तम्, अत्रापि न अननुदात्तं नाननुदात्तम् इति वक्तव्यं। न अननुदात्तम् इति वक्तव्यं, तदा तत्र सङ्गतिः भवति, अन्यथा क्लेशो जायते। अतः यथा यथं तत्र स्वरसञ्चारः प्रवर्तते। नाम तदेव पच् शप् तिप् तत्र धातोः इति अनुदात्तौ सुप्पितौ इति उदात्तादनुदात्तस्य स्वरितः स्वरितासंहितायाम् अनुदात्तानाम् इत्यादिकम् अत्र यथा यथं प्रवर्तते। एकश्रुतिः तु प्रायः नास्ति, परन्तु स्वरितासंहितायाम् उदात्तादनुदात्तस्य स्वरितः इत्येतस्य तु प्रवर्तनं भवितुम् अर्हत्येव। अनन्तरमित्येव इति कथयति मूले। यावद्देवदत्तः प्रपचति शोभनम् इति नाम प्र इत्यस्य एव व्यवधानं प्रचलति, अन्यस्य कस्यापि न। देवदत्तः इत्यनेन व्यवधानम् अस्ति। कथयति तच्चानन्तर्यं सोपसर्गस्य न तिङन्तमात्रस्य इति भावः। प्रपचति इति प्रशब्दः आद्युदात्तः। सम्यक्।
अतः प्रकृते देवदत्तः इत्यनेन व्यवधानं कृतं वर्तते, अतः अयं निषेधः प्रकृते न प्रवर्तते। अतः प्रकृते तिङन्तस्य सर्वानुदात्ततैव अन्ततः भवति इति भावः। समीचीनम्। इति एतावान् विशेषः अस्मिन् सूत्रे वर्तते। अग्रिमं सूत्रमादाय अग्रिमे पाठे उपस्थिताः भविष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिरहृदिवन्तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतराम्। एवञ्च तिङन्तस्वरप्रकरणस्यास्य अस्माकं क्रमे द्वितीय एष पाठः सम्पन्नतां गतः। अग्रिमे पाठे पुनः अग्रिमं सूत्रमादाय उपस्थिताः भविष्यामः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।